अथ 65तमः सर्गः। ततः प्रस्रवणम् शैलम् ते गत्वा चित्रकाननम् प्रणम्य शिरसा रामम् लक्ष्मणम् च महाबलम् युवराजम् पुरस्कृत्य सुग्रीवमभिवाद्य च प्रवृत्तिमथ सीतायाः प्रवक्तुमुपचक्रमुः रावणान्तः पुरे रोधम् राक्षसीभिश्च तर्जनम् रामे समनुरागम् च यथा च नियमः कृतः एतदाख्यायते सर्वम् हरयो रामसन्निधौ वैदेहीमक्षताम् श्रुत्वा रामस्तूत्तरमब्रवीत् क्व सीता वर्तते देवी कथम् च मयि वर्तते एतन्मे सर्वमाख्यात वैदेहीम् प्रति वानराः रामस्य गदितम् श्रुत्वा हरयो रामसन्निधौ चोदयन्ति हनूमन्तम् सीतावृत्तान्तकोविदम् श्रुत्वा तु वचनम् तेषाम् हनूमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै ताम् दिशम् प्रति उवाच वाक्यम् वाक्यज्ञः सीताया दर्शनम् यथा तम् मणिम् काञ्चनम् दिव्यम् दीप्यमानम् स्वतेजसा दत्त्वा रामाय हनुमांस्ततः प्राञ्जलिरब्रवीत् समुद्रम् लङ्घयित्वाहम् शतयोजनमायतम् अगच्छन् जानकीम् सीताम् मार्गमाणो दिदृक्षया तत्र लङ्केति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे तत्र सीता मया दृष्टा रावणान्तः पुरे सती त्वयि सन्न्यस्य जीवन्ती रामा राममनोरथम् दृष्ट्वा मे राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिरक्षिता प्रमदावने दुःखमापद्यते देवी त्वया वीरसुखोचिता रावणान्तः पुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणीधरा दीना त्वयि चिन्तापरायणा अधः शय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया देवी कथञ्चित् काकुत्स्थत्वन्मना मार्गिता मया इक्ष्वाकुवंशविख्यातिम् शनैः कीर्तयता नघा सा मया नरशार्दूलशनैर्विश्वासिता तदा ततः सम्भाषिता देवी सर्वमर्थम् च दर्शिता रामसुग्रीवसख्यम् च श्रुत्वा हर्षमुपागता नियतः समुदाचारो भक्तिश्चास्याः सदा त्वयि एवम् मया महाभागदृष्टा जनकनन्दिनी उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषर्षभा अभिज्ञानम् च मे दत्तम् यथा वृत्तम् तवान्तिके चित्रकूटे महाप्राज्ञवायसम्प्रति राघव विज्ञाप्यः पुनरप्येष रामो वायुसुतत्वया अखिलेन यथा दृष्टमिति मामाह जानकी अयम् चास्मै प्रदातव्यो यत्नात् सुपरिरक्षितः ब्रुवता वचनान्येवम् सुग्रीवस्योपशृण्वतः एष चूडामणिः श्रीमान् मया ते यत्नरक्षितः मनःशिलायास्तिलकम् तत्स्मरस्वेति चाब्रवीत् एष निर्यातितः श्रीमान् मया ते वारिसम्भवः एनम् दृष्ट्वा प्रमोदिष्ये व्यसने त्वामिवानघा जीवितम् धारयिष्यामि मासम् दशरथात्मजा ऊर्ध्वम् मासान्न जीवेयम् रक्षसाम् वशमागता इति मामब्रवीत् सीता कृशाङ्गी धर्मचारिणी रावणान्तः पुरे रुद्धा मृगीवोत्फुल्ललोचना एतदेव मया ख्यातम् सर्वम् राघव यद्यथा सर्वथा सागरजले सन्तारः प्रविधीयता तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्चाभिज्ञानम् राघवाय प्रदाय देव्या चाख्यातम् सर्वमेवानुपूर्व्याद्वाचा सम्पूर्णम् वायुपुत्रः शशंसा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 65तमः सर्गः।